समानं सप्तरश्मिन् गृहीतेनो नमग्नं पित्रोरुपस्थे षट्तमस्य शरदो ध्रुवस्य विश्वादिवोरो धनापप्निवांसम् अभिवक्षये अजरस्थस्थाभितमोदर्विष्णः पूर्याः पदो निदधाति सानो गृहन्त्यूधो अरुषासो अस्य समानं वत्समभिसञ्चरन्ति विश्वग्धेनो विचारतः सुमेके महोदधाने धीरासः पदं कवयो नयन्ति नानाहृदा रक्षमाणा अयुर्गम् शिखासन्तः पर्यपश्यन्त सिन्धो माविलेभ्यो अभवत्सूर्यो दृशेऽन्यः परिकाष्ठासुजेव्ययीरेण्यो महो अर्भाय जीवसे रुद्राजलभवत्सूरवेभ्यो गर्भेभ्यो मघवा विश्वदर्शतः तथा ते अग्ने सुजयं राजोर्दासुर्वादेभिरासुषाणाः उभेयत्लोकेतनजेदधानारदस्सहां प्रणयन्त देवाः बोधामे अस्य वचसो जविष्ठमं निष्ठस्य प्रभृतस्य स्वधावः ईयदित्वो अनुत्वो गृणादिवन्दारुस्ते धर्मं वन्दे अग्ने ये वायवो मामते यन्ते अग्ने पश्यन्तो अन्धं दूलिरादरक्षन् रक्षतान् सुकृतो विश्ववेदादित्सं दयद्रिमवो नागदेवुः योनो अग्ने अररिवाङ्गायुरराजीवा वर्तयदिद्भयेन मन्त्रो गुरुः पुनरस्तुतो अस्मानो विक्रीष्टधर्मं दुरुक्तैः वायस्य प्रविद्वान् मत्तो मत्तं वर्तयदिद्भयेन अतपायस्तवमानस्तुवन्तमग्ने वाकिं नोदुरिराय धायीः मधीर्ययीं विष्टो मातरिस्वाहोदारं विश्वाप्सुं विश्वदेव्यम् धर्मनुष्यासवृक्षस्मा अर्णचित्रं प्रपूषे विभावम् दानविन्नतभन्तवन्माज्ञर्वदो सम्मतस्य चाकन् विषन्त विश्वाण्यस्य कर्मोपस्तुतिं भरमानस्य कालो जिन्युयं सदने जगृभ्रे प्रशस्त्यभर्तशिवे यज्ञयासः सूनायं जगृभयं दयिष्टावश्वासो नरस्योरारहाणाः योनिरस्मो विरीयादिजं भैराद्रोचते वनः विभावाः आदस्य वादो अनोगादिस्वतिरस्तुर्नसर्यामसनामदुद्योन् नयं विपभो नरेषण्यभो गर्भे सन्तं रेषणारेषयन्ति अन्धाः पश्यानदभन्नभिक्षा नित्यासुयीं वेदारो अलक्षन्
महस्य राजजेष देपयद्धन्निनजिनस्य वसूनः पदा उपद्रजम् तमद्रायो विधन्नित् स यो मृडा नराम् नरोदस्योऽश्रवोभिरस्ति जीववीतसर्गः रजस्तस्राणश्रीतयोनौ आयः पुरम् नार्मिणीमदीदेदत्यः कविर्नभन्यो नार्वा शूरो नरो रुक्माच्छदात्मा अभिद्विजन्मात्मीरोचनानि विश्वारजांसि सुजानो अस्तात् रोषायुधिष्ठो अपासधस्थे अयम् सहोतायो द्विजन्मा विश्वादधेवार्याणि श्रपस्या मर्तो यो अस्मै सुषुको ददाश कृत्वा दाश्वान्वो चेदिरग्ने तपस्विता ओदस्येव शरणामहस्य जनिनस्य धनिनः प्रहोषे चितररुषः सदाशनः प्रतिगतो अजेवयोः चन्द्रो विप्रमर्त्यो महो राधन्तमो दिवि प्रेत्ते अग्ने वनुषस्याम मित्रम् नयम् सिंह्यागोषु गव्यवस्वाभ्यो विदधे अप्सुजीजनन् अरेजेताम् रोदसी वाचसा गिरात्रिप्रियञ्जनञ्जरुषामवाः तद्धत्यद्वाम् गुरुमीलस्य सोमिनः पवित्रासो नदधिरे स्वाभुवाः धक्रतुम् विदतम् गानुमत्तमुतश्रुतम् वृषणापश्चावतः आवाम् भूषान् क्षितयोजन्मलोकस्य प्रवाच्यम् वृषणादक्षसे महे मृताय भगतो जगन्वते प्रोत्रयासिन्यावीतो अध्वरम् प्रसाक्षिजयसुरजामहि प्रियर्जावानामृतमाधोषतो बृहति युवम् दिवो हतो गच्छमा भुवम् कान्नधुर्युपयुञ्जाधे अमः मही अत्र महिना वारमण्डतो रेणभस्तुज आसत्मन्धेन वाह वरम् जिसूर्यमानिमृता वृषतस्तक्ववीरीव आमृताय केशिनीरनूषकमित्रयत्रवरुणघातुमक्षधः भस्मनादृजतम् पिन्दतम् धियो युवम् विप्रस्य मन्मनाभिरज्यतः योवाम् यज्ञेश्च समानो हता सति कविर्होता जगति मन्मसाधनः वाहनम् गच्छतो वीतो अध्वरमच्छागिरस्तु मलिन्दम् तमस्मयो युवाम् यज्ञे प्रथमा गोधीरञ्जतरुतावानामनसो न प्रयुक्तिषु मन्मना संयतागिनो दृक्षता मनसा रेवता स्वाथे रेवद्वयो ददासे रेवता स्वाथे नरा मायाभीरितभूतिमाहीनम् वाञ्जावोह धन्नोत सिन्धवो न देवत्वम् पनयो नानसुर्मघम्
वस्त्राणि बीभसावसाधे यो रक्षिद्रामन्तवो हसद्गाः अपाविरतमृतानि विश्वऋतेन मित्रावरुणासु चेथे एतत्सनत्वो विचिकेतदेषाम् नत्यो मन्त्रः कविशस्तर्घावान् हन्ति चतुरश्रिरुद्रो देवनिलोह प्रथमाजूर्यन् अपादे विप्रथमा पद्मतीनाम् तस्तद्वाहम् मित्रावरुणाचीकेत गर्भो भारम्भरत्याचीदस्य ऋतम् विभक्तिनृतन्नितारीत् यन्तमित्परिजारङ्कनीनाम् पश्यामसिनोपनिपद्यमानम् पुनर्वप्रज्ञापिततावसानम् प्रियम् मित्रस्य वरुणस्य धाम नश्यो जातो आनभीरुरर्भाकनिक्रलत्वलयदूर्ध्वसानः नः प्रमित्रे धामवरुणे गृणन्ताः आधेनवो मामतेजमवन्ते ब्रह्मप्रियम् दीपजम् स्वस्मिन्मुहरन् विद्वोभिक्षेतवयुनानि विद्वानासा विवासन्नदीविमुरुष्येत् मित्रावरुणा हव्यजुष्टिम् नमसा देवावसावृत्या अस्माकम् ब्रह्मकृतनासु दह्या अस्माकम् वृष्टिर्दिव्यासु पारा महस्सुजोषाः हव्येभिर्मित्रावरुणानहोभिः भृतेर्भृदस्नो अधयद्वामस्मे अध्वर्यभो न धीतिभिर्भरन्ति अस्तु दर्भामनः प्रयुक्तिरयाः मित्रावरुणासु वृत्तिः यद्वाम् विदधे होताम् वाम् भूरवृषणाभिलक्षणम् दीपाय धेनुरदीतर्वृताय जनाय मित्रावरुणाः विद्ये विनोति यद्वाम् विदधे समर्याम् सरातौ व्योमानुषो न होता उतवाम् वृक्षुमध्यास्पन्दो गावापश्च पीपयन्त देवीः उतो नो अस्य भूर्यः प्रत्यब्दम् दीपम् पातम् प्रयासमुश्रियायाः कृष्णार्णवम् वीर्याणि प्रवोचन्यः पार्थिवानि विभमे रजांसि यो अस्तभायदुत्तरम् तथस्थम् विचक्रमाणस्वेदोरुगायः तदृष्णस्तमते वीर्येण मृगो न भीमः पूचरोगीरिष्ठाः यस्याऋषु विक्रमणेष्वधिक्षयम् त्रिभुवनानि विश्वाः प्रविष्णवे सूषमे तुमन्वगिरिक्षितमुरुगाजाय वृष्णे यजिरम् दीर्घम् प्रयतम् ततस्तमेको विमयेत्रिभिः यस्य त्रिपूर्णामधूना पदान्यक्षीयमाना स्वधया वदन्ति यवद्विधातो पृथिवीमुदद्यामेको दाधारभुवनानि विश्वा तदस्य प्रियमभिपातो अस्याम् नरो यत्र देवयवो वदन्ति दुर्गमस्य दैवन्धूरित्या विष्णोः पदे परमे मध्वमुत्साह
न्यस्तसिगमध्ये यत्र गावो भूरि शृङ्गा अयासाः अत्राहतदूरुगायस्य पृष्ठः परमम् पदमपभाति भूरि रवः पान्तमन्धसोऽधियाजते महेशूराय विष्णवेदार्चना यासानूनि पर्वतानामताभ्यामवस्तस्तदुरर्वदेव साधुनाः एषमिच्छा समरणम् श्रीवतोरिन्द्राः विष्णो सुतपावामुष्यति रामर्चाय प्रतिधीयमानमित्युदानो रसनामोरुष्यथाः आयीम् बद्धन्ति मह्यस्य पुंस्यन्ति मातरा नयति वेदसे भुजे पुत्रो परम् परम् पितुर्नाम कृतीलमधीरोचने दिवः तत्तदितस्य पुंस्यम् गृणीमसीवस्य मातुरावृतस्य मीरुषाः नः पार्थिवानि त्रिभिरुक्तमिष्टोरुगायाय दीपसे लेलितस्य क्रमाणे स्वदृशो भिक्षाजमत्यो भुरण्यति द्वितीयमस्य न किरातदर्शति भजश्च न पदयम् तः पदत्रिणाः ऋद्भिः साकम् न बलिम् च रामभिश्चक्रम् न वृत्तम् यदीन्द्रयीविबले बृहच्छरीरो विमानरुक्तभिर्युवकुमारप्रत्येत्याहवम् भवामित्रो न सेव्यो घृतासु निर्विभूतद्युम् न ये वजापु सप्रथाः भादे विष्णो विदुषाः चिदध्यस्तोमो यज्ञश्चराढ्यो हविष्मता पूर्याय वेदसे नवीयसे सुमध्यानये विष्णवेदरासि यो जातमस्य महतो मयिग्रमत्से दुष्णवो निर्युज्यम् विदभ्यासत् तमुस्तोदारः पूर्णम् यथा वितरितस्य गर्भम् यनुषा विवर्तन आस्य जानन्तो नाम चिद्विवर्तनमहस्ते विष्णो सुमतिम् भजामहे राजावरुणस्तमस्मिनाकृतम् सतम् समानूतस्य वेधसाः राधारक्षमुत्तममहर्दितम् व्रजम् च विष्णस्य जीवान्नपोर्नुते आयो विवाय सुचथाय देव्यरिन्द्राय विष्णः सुकृते सुकृत्तरः मेधाजन्मस्पृहसहार्यमृतस्य भागे यजमानमाभजत् अभोज्जग्निर्नौदे चन्द्रामत्यावो अर्तिषा आयुक्षातमस्मिना जातवेदथम् रासावीद्देवस्य विता जगत्पृथक् यद्युञ्जाते वृषणमस्मिनारथम् घृतेन नो मधूनाक्षत्रमुक्षतनम् अस्माकम् ब्रह्मकृतनासु निन्नतम् भजम् धनासूदसाता भजेमहि सर्वाङ्क्रीलक्ष्यो मधुवाहनो रथो धीरास्वो अस्मिनोर्यातु सुष्टुतः बन्धुरो मघवा विश्वसौ भगस्वन्नावक्षद्विपदे चतुष्पदे आनवोर्जम् वहतमश्विना युवम् मधुमत्या नः प्रसयामि निक्षिपतम्
राजस्थानिष्ठन्नीरवां वृक्षणं सेनो भगवतं सदाहुआ इमं भगवं जगदीर्घधत्तो इमं विश्वेषु भुवनेष्वन्तः इममग्निं च मृगणाभवश्च वनस्पतीं यश्विना वैराजेधाम् इमं हस्तो भिषजा भेषजे भिरसो हस्तो रक्षा आराच्येभिः अतो क्षत्रमधिधत्तमुग्रायो मां नमिष्टान् मनसा ददासा वसुनो अविवादयमनाः औषध्यो वां प्रियस्वस्वादेववादिरूति ओवां दासस्तु मतये निदस्येन सूयध्ये नमसा पदेवोः विगतमस्मे रेवतीः पुरं धीः कामप्रेणे भवनसाचरन्ता हयद्वां तौज्ञानमेवरुनिमध्ये अन्नसोधाजीवज्ञः उपवाममशरणं गमेयं सूरोगात्मपदयभिदेवैः वस्तुतिनौ सत्यमूलुष्येन्मामाविमेपदत्रिणी विदुग्धा मामे दोदसादयस्थितो दात्रियद्वां बद्धस्मनिगादादिक्षाम् नमागरन्नद्यो मातृकमादासायधीं सुतमुग्धमबाधूः शिरोजस्य त्रैतनोऽभितक्षत् स्वयं दासपुरो अंसावविग्ध दीर्घतमामथेयो दुर्गान्तसमे युगे अपामर्थं यतीनां ब्रह्मा भवति सारथिः प्रज्ञावादित्ये पृथिवीरितावृथा महेस्तोले वितथेन प्रचेतसा देवेभ्ये देवपुत्रे सुतंससेत्थाधिया वार्याणि प्रभूषतः गुरवन्ये पितुरसुरो मनो मातुर्महिस्वतपस्पर्धवीमभिः सुरेतसा पितरा भूमचक्रसुरुप्रजाया अमृतं भरीमभिः नमस्तुतं सो महीजज्ञर्मातः पूर्वजित्तने साधुश्च सत्यं जगतश्च धर्माणि पुत्रस्य पादः पदमद्वयाविनः ते मालिनो ममिने सुप्रतेजसो जामीशयो नीमिथुना समोकसा नव्यं नव्यं तन्तुमातन्वते जिविषामुग्रे अन्तः कवयस्तु गीतयाः तद्राजो अद्युतविदुर्वरेण्यं वयं देवस्य प्रसवेव नामहे अस्मभ्यं या वा पृथिवी सुकेतुना रयिं दत्तं वसुमन्तं तदग्निरम् या वा पृथिवी विश्वदं भुवरतावरीरजसोधारयच्छवि जन्मानि धिषणे अन्तरीयते देवो देवी धर्मनासूर्यसुचिः
द्रव्यजा महिनी असस्तता पिता माता च भुवनानि रक्षतः दृष्टमेव पुष्ये येन रोदसी पिता यत्सीमभिरूपैरवासयत् वर्ण्यः पुत्रः पित्रोः पवित्रवान् पुनातिधीरो भुवनानि मायया देवं च कृष्णं प्रणवं सुमेधसं विश्वाहा शुक्रं वयो अस्य दुःखता अहं देवानामपसामपस्तमोजो जजानरोदसी विश्वसम्भुवा यो ममेरुगसी शुक्रपूजजाजरे विस्तम्भरे विस्तमाजुजे येनो गृणाने महिने महिश्रवाः क्षत्रं वा पृथिवीदासतो बृहत् येनाभिवृष्टिस्ततनाम विश्वः धनायमोजो अस्मेवम् श्रेष्ठं जविष्ठो न आजगन्तिमीयते दूत्या अन्तर्जरूतिषा नलिन्द्यमजमतं यो महाग्रोज्ञेन भ्रातर्गुणयद्भूतिमोदिमा एकं चमसं चतुरः कृणोदन तत्त्वो देवा अब्रुवन्नद्भागमम् सौधन्वनादिज्येमाकरिष्यसाकं देवैर्यज्ञासो भविष्यता अस्मिन् दूतं प्रति यदब्रवीधराश्वक्तप्रोरथमुदेह तत्त्वाः येनुक्तत्वायुपसाकत्वाग्राणिघ्रातरनुवस्कृत्येवासि ध्रुवां सर्वमस्तदा पृच्छतकेरभूत्यस्य दूतो न आजगन्य रामात्यमसां चतुरः कृतानादित्वट्टाज्ञास्मन्तन्यानये रामैनाब्रवीच्छमदं वेदे ममानमनिन्द्रितो अन्यानामानि कृण्वते सुते सदाम् अन्यैरेणाम् आनामभिस्फलत् इन्द्रोहरीयुजे अस्ति नारदं बृहस्पतिर्विश्वरूपामुपाजत विभावाजो देवान् गच्छदस्प्रभो यज्ञं भागमेतन निष्कर्मणो गामरिणीतधीतिभर्याजनं दायुवसापाग्रेणोतन सौधन्वना अस्मदस्मरथमुपदेवायातन गिरमूलकं पीभरेत्यब्रवीतमेदं बाघाविपदामुञ्जने जनम् सौधन्वनायदिरन्ये महर्यसत्क्रिये घासवने मादुराद्धै आपो भूजिष्ठालित्येको अब्रवीदग्निर्भूजिष्ठलित्यन्यो अब्रवीत् अन्तर्यन्तीं बहुभ्यप्रेको अब्रवीद्रामदन्तश्चमसाविंशत श्रोणामेकावुदकं गामवादति मांसमेकः किंदति सूनयाभृतम् आयेन्द्रजस्वकृतेको अपाहरत्यं पुत्रेभ्यः पितरा उपावतुः उद्वत्स्वस्मागृणोतनादृणं विवत्स्वमस्य नरः
अगोच्यस्य यदसस्तना गृहे दधत्येतमृभवो नानुगच्छता सम्मेन्द्रियद्गुणाना वर्जसस्पदत्परस्मित्तात्यापितरावासतुः असपदयः सहस्रम् बाधलेयः प्राब्रवीत्प्रोतस्मा अब्रवीतना श्रुत्वाम् सर्वस्तदा वृक्षागो ह्यकजन्मो अबुबुधत् स्वानम् हस्तो बोधयितारमब्रवीत् संवत्सर इदमव्याप्यर्किल दिवायादिमरुतो भोग्याग्निरयम् वातो अन्तरिक्षेण याति अद्भिर्यादिवरुणस्तमुद्रैर्युष्मान् इच्छन्दस्तमसो न पादः मानो मित्रो वरुणो अर्यमाजरिन्द्रर्भुक्षा मरुतः परित्यन् यद्वाजिनो देवजातस्य सप्ते प्रवक्ष्यामो विदधे वीर्याणि यन्यर्मजाले प्रावृतस्य दातिङ्गृभीतामुखतो नयन्ति नरो मे यद्विश्वरूप इन्द्रापूष्णोऽप्येधिपाताः वेदच्छाकः पुरो अश्वेन वाजिना पूष्णो भागो नीयते विश्वदेव्यः समर्पदास्पत्ते देवं सहस्रवसाय लिम्बति विष्यामृतसो देवयानं कर्मानुषाः पर्यस्वन्नयन्ति प्रथमो भागले यज्ञं देवेभ्यः प्रतिवेदयन् नयः ओनाध्वर्युरावयाग्निबिन्धोऽग्रावग्रामपुनरं वासुविप्रः तेन यज्ञेन स्वरं कृतेन सृष्टेन भक्षणावृणध्वम् उपव्रस्तामुदयेयोपवाहाश्चशानं ये अश्वयूपाय दक्षति ये चार्वते पतनं सम्भरं जितो देधामभिगोर्तिर्मयिन्वतु सुपत्रागात् सुमन्मेधायमन्न देवानामासामुपवीतपृष्ठः अन्मेदं वित्राऋषयो मदन्ति देवानां पुष्टे च कृमासु बन्धुम् यद्वाजिनो धामसंसारमर्पतो यासीर्हन्यारसनारज्जूरस्य विद्वाधास्य प्रभृतमास्ये हेतुनं सर्वाता ते अपि देवेष्वस्तु यदस्वस्य क्रविणो मक्षिका सयद्वास्वरो स्वधीतो वित्तमस्ति तद्भस्तयोस्वविदुर्यन्नकेषु सर्वाता ते अपि देवेष्वस्तु यदुमध्यमुदरस्य भवादिजामस्य क्रविणो गन्धो अस्ति मृगादच्च वितारः कृण्वन्तु तमेधं श्रुतवाकं वदन्तु यत्ते गात्रायज्ञिना वच्यमाना दधिशूलं निहतस्य वधावति मातद्भूम्यावाश्रीषन्मातृणेषु देवेभ्यस्तदुषद्भ्यो रातमस्तु ये राज्यं परिपश्यन्ति भक्तं ये माहुस्सुरभिर्निर्हरेति
येषार्मतो मांसभिक्षमुपासतमुतो तेषामभिगोर्त्यन्मयन्मतो अन्येक्षणम् मांसमुखायापात्राणि योष्णासेचनानि तरुणामङ्कासूनाः परिभूषन्तस्मम् विक्रमाणम् विवदनम् विवर्तनम् यच्च वद्भिः समर्पतः यच्च पपो यच्च घासिम् जघासु सर्वादा ते अपि देवेष्वस्तु वाग्यध्वनयेद्धूमकम् धर्मोघाभ्राजम् अभिविक्तदग्भिः इष्टम् नीलमभिगोक्तम् वषट्कृतम् तम् देवासः प्रतिगृह्णम् च स्मम् यतस्वायवादमुपस्मृणम् च धीवासम् जाहिरण्यान्यस्मै सन्दानमर्मम् सम्प्रग्नीशम् प्रिया देवेष्वायामयन्ति यदित्ते सा देवसा सुकृतस्य पाष्ण्याः भागसजावातुतोद देवता हविषो अध्वरेणुर्वादा ते ब्रह्मणा सूदयामि अजस्पृन्दत्वाजिनो देवबन्धोर्मङ्घीरस्वस्य स्मृतिविस्ममेति अच्छिद्रागात्रा भजुनारणोदपरस्पररणभृष्याभिसस्ता एकस्पष्टरस्पस्याभिसस्ताद्वायन्तारा भवतस्तथा ऋतुः ते गात्राणामृतुधा गृणोमिता गावृन्दानाम् पयोऽन्यग्नौ मात्वा तमत्प्रिय आत्मा प्रियन्तम् मा स्मृतिस्तन्वा आदिष्टिमत्ते माते गन्धर्विभस्ताधिगागच्छिद्रागात्राण्यसिनामिधूगः नमामुदेतम् वीयसे नरिष्यसि देवा विलेषु पतिभिस्तुतेभिः अधीदेयुञ्जापृषादि अभूतामुपास्ताद्वाजी धुनिरासभस्य द्रव्यम् नो वाजी स्वस्यम् वंसः पुत्रा उतविश्वापुषम् भयम् नागास्त्वम् नो अदीतिस्तृणोतु क्षत्रम् नो अश्वो मनताम् अभिष्मावाने रक्तम् प्रथमम् जायमानभृत्याम् स वज्रादुतमाहुरीशात् सेनस्य पक्षहरिणस्य बाहूपस्पत्यम् मही जातम् ते अर्वन् इमेन दत्तम् धृतयेन मायुनगिन्द्रायेनम् प्रथमो अध्यतिष्ठत् गर्भो अस्य रसनाम गृह्णात् सूरावस्वम् वसवो निरदष्टान् अधीयमो अस्याः दित्यो अर्भन्नसिकृतो गुप्त्येन व्रतेन असिसोमेन समयाभिवृत्त आहुस्ते त्रीणि गिरिबन्धनानि त्रीणिदावर्दिविबन्धनानि त्रीण्यप्सुत्रेण्यन्तः समुद्रे देवमे वरुणश्चान् सर्वम् यत्रादाहुः परमञ्जलित्रम् मा देवादिन्नमवार्जनानि मा सभानाम् समितम् विधाना अत्रा ते भद्रारसनाभस्यमृतस्य अभिरक्षन्ति गोपाः आत्मानम्
ते मनसा राजजानामवोदिवा पतयन्तं पतङ्गम् शिरो अपश्यं पथिभिः सुखेभिरधेनुभिर्जेहमानं पतति अत्राते रूपमुत्तममपश्यन्तीयमानविलापदे गोः यदा देवत्तो अनुभोगमानलादित्रशिक्षपोषधीरजीतः अनुत्वारथो अनुमर्यो अनुभन्नकृतामोऽनुभगः अनुप्रातासस्तमसख्यमीयुरनो देवाममिरे दीर्यन्ते हिरण्यसिंहो यो अस्य पादामनो जभावरजिन्द्र आसीत् देवाजिदस्य विरज्यमाजन्यो अर्वन्तं प्रथमो अद्य तिष्ठति ीर्मान्तासस्यनीकमध्यमासंसूरनासो दिव्यासो अत्याः हंसाजीवश्रेणिसो यतं ते यदाक्षेणुर्दिव्यमध्ममस्वाः तव शरीरं वदयष्मर्वन्तव चित्तं भातजिभद्रजीमान् तव शृङ्गारि विष्णीता पुरुत्रारण्येषु जद्भूराणाचरन्ति उपप्रागाच्छसनं राज्यर्वादे भद्री चामनसालीध्यानः अतः पुरोनीयते नाभिरस्यानुपश्चात्कवयो यन्ति रेभाः उपप्रागात् परमं यत्सदस्तमर्भावितरं मातरं च देवान् दुष्टतमोहिगम्यासाश्चेतासुदेवान्यानि तस्य वामस्य फलितस्य होतस्तस्य भ्राता मध्यमो अस्य स्नाः द्वितीयो भ्राता घृतपृष्ठो अस्यात्रावस्यं विस्पतिं सप्तपुत्रम् तपत्रयं गन्धिरथमेकचक्रमेको अश्वो वहति सप्तनामा नाभिचक्रमजरमनर्मं यद्देवा विश्वाभुवनाधितस्तुः इमां रथमधिके सप्तदस्तः सप्तचक्रं सप्तवहन्ति स्वाहा सप्तस्वसारो अभिसंगमन्ते यत्र गवां विहिता सप्तनाम ओदजविसप्रथमं जायमानमस्सन्वन्तं यदनस्ताभिभक्ति भूम्यास्मृगात्मात्मस्मृत्वो विद्वां समुपगात् पृष्टो मेतत् आकः पृच्छामि मनसा वीजानं देवानामेनानिहिता पदानि वत्से भक्षयेभिः सप्ततन्त्रोञ्जिरत्मिरे कवचभूतबाहु अधीविद्वाञ्चिकिदृशस्ति तत्र कवीन् पृच्छामि विद्वनेन विद्वान् निजस्तस्थं भरलिपालजां सिजस्य रूपे किमपि स्विरेकम् इहव्रजिद्विजयी मङ्गवेदास्य वामस्य निहितं पदं वेः शीर्ष्णः क्षीरं दुह्वते गावो अस्य बभ्रिं वसानामुदकं वदावुः माता पितरमृतापभाजदीर्घग्रेवनसा संविदग्रे स्वामीभत्सर्गर्भरसानि विद्धानमस्वन्तजिदूपवाकनीयुः
माताधीर्दक्षिणाया अतिष्ठद्गर्भो वृजनेष्वन्तः मे तत्सो अनुगाम पश्यद्विश्वरूप्यम् पृषयो जलेषु विश्रो मातृस्त्रीन् पितॄन् बिभ्रते गाभूर्भस्तस्थौ हेमवद्लापयन्ति मन्त्रयन्ते दिवो अमुष्य पृष्ठे विश्वविदं वाचमविश्वमिन्वाम् द्वादशानं नहि तज्जलाय वर्तत्तिचक्रं परिज्ञामृतस्य आमुत्रा अग्ने मिथुनासो अत्र सप्तशतानि विंशतिश्च शतुः पञ्चपादं पितरं द्वादशाकृतिं दिवाहुः परे अर्धे पुरीषिणम् देवे अन्योपारे विदक्षणं सप्तचक्रे शलराहुरक्षितम् पञ्चारे चक्रे परिवर्तमाने तस्मिन्नादस्तुर्भुवनानि विश्वाः तस्यनाक्षस्तप्यते भूरि भारस्वनादे मनसि युज्यते सनाभिः तदेविचक्रमजरं विवावृतमुत्थानायां कृतयुक्तावहन्ति सूर्यस्य चक्षुरजसैत्यावृतं तस्मिन्नार्पिता भुवनानि विश्वाः साकञ्जानां सप्तधमाहुरे गतं षडिज्यवारिषयो देवचाजिति एषाविष्टानि विहितानि धामसस्थात्रेणेजन्ते विकृतानि रूपसः स्त्रियस्रतीस्तान् मे पुंसाः पश्य दक्षन्नान्नविचेदन्तः रमेयः पुत्रस्य यीमाचिकेतयस्तानि जानात्स पितुष्पिता सत् ममः परेण परयेणावरेण पदावत्सं बिभ्रतीनोरुदस्तात् सा कज्ञेजीकां सिदर्थं परागात्मस्वित्सूते नहि यूथे अन्तः ममः परेण पितरं यो अस्यानुवेद परयेणावरेण ीयमानक्त इह प्रवोचद्देवं मनः कृतो अधिप्रजातम् ये अर्वान्तस्तान् उपराजाहुर्ये परान्तस्तान् अर्वाच आहुः इन्द्रश्च यागत्वतः सोमतानि धुरानयुक्ता रजसो वहन्ति वासुपन्ना सयुजा सखा जातमानं वृक्षं परिषस्व जाते तयोरन्यः पित्तलं स्वाध्वत्यलस्मन्नन्यो अभिजागसीति तत्रासुपन्ना अमृतस्य भागमनीदेशं विदधा विस्वरन्ति इनो विश्वस्य भुवनस्य गोपाः समाधिरः पाकमत्राविवेश यस्मिन् वृक्षे मध्वतस्य पर्णानि विशन्ते सुपते चाधिविश्वेः तस्येदाहुत्युत्तलं स्वाध्वग्रे तन्नोन्न सद्यः पितरं न वेद गायत्रे अधिगायत्र माहितन्त्रैष्टुभात्रैष्टुभन्निरदक्षत तद्वाजगज्जगत्याहितं फलं ययुक्तद्विदुस्ते अमृतत्वमानसुः गायत्रेण प्रतिनिमेते अर्कमर्केण दामत्रैष्टुभेन वाकम्
वाकेन भागम् द्विपदा चतुष्पदाक्षरेण मिमते सप्तमानीः जगता सिन्धुम् दिव्यस्तभाजद्रथम् तरे सूर्यम् पर्यपश्यत् गायत्रस्य सविधस्तिस्राभस्तुतो बन्धा प्रवीरिते महित्वा उपक्वये सुमधाम् धेनुमेताम् सुभस्तो गोधुगुदो हतेनाम् श्रेष्ठम् समम् सविता सामिषन्नोभिद्धो घर्मस्तदृशु प्रवोचम् ब्रह्मदेव सुमत्रीमसूनाम् तत्समिच्छन्ति मनसाभ्यागात् दुरामश्रिभ्याम् वयो अज्ञेयम् सावद्धताम् महते सौभगाय गौरमी वेदनुवत्सम् विशन्तम् मूर्धानम् लिङ्गकृणोन्मातबाबु सुप्रानम् धर्ममभिभावसानामिमातिमायुम् भजते पयोभिः अयम् प्रतिम् तेजेन गौरभीवृतामिमातिमायुम् धरनावधिस्मृता साहित्यभिर्निहितकारमत्यम् विद्युद्भवम् दीप्तिमौलिमौहता अनच्छाये दुर्गाग्जीवमे दध्रुवम् मध्यापस्यानाम् जीवो मृतस्य चरति स्वधाभिरमत्यो मत्येनाशयोनिः अपस्यम् गोपामलीपद्यमानमाचपराचपतिभिः सरन्तम् सद्धिजीर्णसानावारीमत्रिभुवानेष्वन्तः चकारनसो अस्य वेदययीम् ददर्दहिर्हिन्नुतस्मात् समादर्यो नापरीवीतो अन्तर्बाहुः प्रजानिर्वेदिमाविवेश यौर्मे पिता जयिता नाभिरत्र बन्धुम् मे माता पृथिवी महीयम् कालयोस्तम्भो निरन्तरत्रापिता दोहितर्गर्भमाधात् पृच्छामि त्वापरमन्तम् पृथिव्या पृच्छामि यत्र भुवनस्य नाभिः पृच्छामि त्वामृष्टो अश्वस्य नेतः पृच्छामि वाचः परमं व्योम इयम् वेदिः परो अन्तः पृथिव्या अयम् यज्ञो भुवनस्य नाभिः अयम् सोमो वृष्णो अश्वस्य नेतो ब्रह्मायम् वाचः परमं व्योम सप्ताभ्यगर्भभुवनस्य वेदो विष्णोस्तिष्ठन्ति प्रतिशामि धर्मणि ते धीतिभिर्मनसा देवी पश्चितः परिभुवः परिभवन्ति विस्मताः न विजानामि यदि भेदमस्मि निन्यः सन्नद्धो मनसा चरामि रामागन् प्रथमजातस्यादिद्वाचो अस्मु वे भागमस्याः अपाङ्गाङ्गेति स्वधयाग्रभीतो मत्यो मत्येः नाशयोनिः आस्वम् दाविषोचीनाः वियन्तान्या अन्यम् चैक्यम् नरचैक्यरण्यम् निजो अक्षरे परमेभ्यो मन्यस्मिन् देवाधिविश्वे निषेदुः यस्तन्न वेद किदृशकरिष्यति तद्विदस्तयिमे समासते भगवतीः भूया अथो वयम् भगवन्तः स्याम
अद्भिर्णमध्ये विश्वदानीन्द्रियदुग्धमुग्रमाकरन्ति गौरीर्मे माञ्जसलिलानि दक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमेन्द्रोऽन्य तस्याः समुद्रा अधिविक्षरन्ति तेन जीवन्ति प्रतिसहस्रः तदाक्षरक्षरम् तद्विश्वमुपजीवति शकमयम् धूममारादपस्यम् विषुवता वरयेनावरेण क्षणम् कृष्णेमवदन्त वीरास्तानि धर्माणि प्रथमान्यासन् केशिन ऋतुधा विचक्षते संवत्सरेव पतयेकयेषाम् शिष्यमेको अभिचष्टे सचे भद्रादिवेकश्च ददृशेन रूपम् सत्त्वादिवाक्परिमिता पदानितानि विदुर्ब्राह्मणायेम भीषिणाः गुहात्मे निहितारेङ्गयन्ति तुरीयम् वाचो मनुष्या वदन्ति इन्द्रम् मित्रम् वरुणमध्यमाधुरथो दिव्यस्वरूपन्नो गरुत्पाहाने एकम् सद्विप्रा बहुधा वदन्त्यग्निम् धर्मादरिष्वानमाहुः అమ్మ దయ ఉంటే అన్నీ ఉన్నట్టే. శ్రీ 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 లలితా త్రిపుర సుందరి పీఠం సింహాచలం.